श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। सप्तविंशः सर्गः त्रिजटा स्वप्नः इत्युक्ता सीतया घोरा राक्षस्य क्रोधमूर्छिताः इत्युक्ता सीतया घोरा राक्षस्य क्रोधमूर्छिताः काश्चिज्जग्मुस्तदाख्यातुम् रावणस्य तरस्विनः काश्चिज्जग्मुस्तदाख्यातुम् रावणस्य तरस्विनः इत्युक्ता सीतया घोरा राक्षसस्य क्रोधमूर्छिताः काश्चिज्जग्मुस्तदाख्यातुम् रावणस्य तरस्विनः। ततः सीतामुपागम्य राक्षस्यो घोरदर्शनाः ततः सीतामुपागम्य राक्षस्यो घोरदर्शनाः पुनः परुषमेकार्थम् अनर्थार्थमता ब्रुवन् पुनः परुषमेकार्थम् अनर्थार्थमता ब्रुवन् ततः सीतामुपागम्य राक्षस्यो घोरदर्शनाः पुनः परुषमेकार्थम् अनर्थार्थमदाब्रुवन्। अद्येदानीं तवानार्ये सीते पापविनिश्चये अद्येदानीं तवानार्ये सीते पापविनिश्चये राक्षस्यो भक्षयिष्यामो मांसमेतद्यथा सुखम् राक्षस्यो भक्षयिष्यामो मांसमेतद्यथा सुखम् अद्येदानीं तवानार्ये सीते पापविनिश्चये राक्षस्यो भक्षयिष्यामो मांसमेतद्यथा सुखम्। सीतां ताभिरनार्याभिः दृष्ट्वा सन्तर्जितां तदा सीतां ताभिरनार्याभिः दृष्ट्वा सन्तर्जितां तदा राक्षसी त्रिजटा वृद्धा प्रबुद्धा वाक्यमब्रवीत् राक्षसी त्रिजटा वृद्धा प्रबुद्धा वाक्यमब्रवीत् सीतां ताभिरनार्याभिः दृष्ट्वा सन्तर्जितां तदा
राक्षसी त्रिजटा वृद्धा प्रबुद्धा वाक्यमब्रवीत् आत्मानं खादता नार्या आत्मानं खादता नार्या न सीतां भक्षयिष्यथ न सीतां भक्षयिष्यत आत्मानं खादता नार्या आत्मानं खादता नार्या न सीतां भक्षयिष्यथ न सीतां भक्षयिष्यत जनकस्य सुतामिष्टां जनकस्य सुतामिष्टां स्नुषां दशरथस्य च स्नुषां दशरथस्य च जनकस्य सुतामिष्टां जनकस्य सुतामिष्टां स्नुषां दशरथस्य च स्नुषां दशरथस्य च आत्मानं खादता नार्या न सीतां भक्षयिष्यत जनकस्य सुतामिष्टां स्नुषां दशरथस्य च स्वप्नो ह्यद्य मया हृष्टः स्वप्नो धृत्य मया दृष्टः दारुणो रोमहर्षणः दारुणो रोमहर्षणः स्वप्नो ह्यद्य मया दृष्टः स्वप्नो ह्यद्य मया दृष्टः दारुणो रोमहर्षणः दारुणो रोमहर्षणः राक्षसानामभावाय राक्षसानामभावाय भर्तुरस्याजयाय च भर्तुरस्याजयाय च राक्षसानामभावाय राक्षसानामभावाय भर्तुरस्याजयाय च भर्तुरस्याजयाय च स्वप्नो ह्यद्य मया दृष्टः दारुणो रोमहर्षणः राक्षसानामभावाय भर्तुरस्याजयाय च एवमुक्तास्त्रिजटया एवमुक्तास्त्रिजटया राक्षस्य क्रोधमूर्छिताः राक्षस्य क्रोधमूर्छिताः एवमुक्तास्त्रिजटया एवमुक्तास्त्रिजटया राक्षस्य क्रोधमूर्छिताः राक्षस्य क्रोधमूर्छिताः सर्वा एव ब्रुवन् भीताः सर्वा एव ब्रुवन् भीताः त्रिजटां तामिदं वचः त्रिजटां तामिदं वचः सर्वा एव ब्रुवन् भीताः सर्वा एव ब्रुवन् भीताः त्रिजटां तामिदं वचः त्रिजटां तामिदं वचः एवमुक्ता त्रिजटया राक्षस्य क्रोधमूर्छिताः सर्वा एव ब्रुवन् भीताः त्रिजटां तामिदं वचः कथयस्व त्वया दृष्टः कथयस्व त्वया दृष्टः स्वप्नोऽयं कीदृशो निशि स्वप्नोऽयं कीदृशो निशि कथयस्व त्वया दृष्टः कथयस्व त्वया दृष्टः स्वप्नोऽयं कीदृशो निशि स्वप्नोऽयं कीदृशो निशि तासां तु वचनं श्रुत्वा तासां तु वचनं श्रुत्वा राक्षसीनां मुखाच्युतम् राक्षसीनां मुखाच्युतम् तासां तु वचनं श्रुत्वा तासां तु वचनं श्रुत्वा राक्षसीनां मुखाच्युतम् राक्षसीनां मुखाच्युतम् कथयस्व त्वया दृष्टः स्वप्नोऽयं कीदृशो निशि तासां तु वचनं श्रुत्वा राक्षसीनां मुखाच्युतम् उवाच वचनं काले उवाच वचनं काले त्रिजटा स्वप्नसंश्रितम् त्रिजटा स्वप्नसंश्रितम् उवाच वचनं काले उवाच वचनं काले त्रिजटा स्वप्नसंश्रितम् त्रिजटा स्वप्नसंश्रितम् गजदन्तमयीं दिव्यां गजदन्तमयीं दिव्यां शिबिकामन्तरिक्षगां शिबिकामन्तरिक्षगां गजदन्तमयीं दिव्यां गजदन्तमयीं दिव्यां शिबिकामन्तरिक्षगां शिबिकामन्तरिक्षगाम् उवाच वचनं काले त्रिजटा स्वप्नसंश्रितम् गजदन्तमयीं दिव्यां शिबिकामन्तरिक्षगाम् युक्तां हंससहस्रेण युक्तां हंससहस्रेण स्वयमास्थाय राघवः स्वयमास्ताय राघवः युक्तां
हंसः सहस्रेण युक्तां हंससहस्रेण स्वयमास्थाय राघवः स्वयमास्ताय राघवः शुक्लमाल्याम्बरधरः शुक्लमाल्याम्बरधरः लक्ष्मणेन सहागतः लक्ष्मणेन सहागतः शुक्लमाल्याम्बरधरः शुक्लमाल्याम्बरधरः लक्ष्मणेन सहागतः लक्ष्मणेन सहागतः युक्तां हंससहस्रेण स्वयमास्ताय राघवः शुक्लमाल्याम्बरधरः लक्ष्मणेन सहागतः स्वप्ने चाद्य मया दृष्टा स्वप्ने चाद्य मया दृष्टा सीता शुक्लाम्बरावृता सीता शुक्लाम्बरावृता स्वप्ने चाद्य मया दृष्टा स्वप्ने चाद्य मया दृष्टा सीता शुक्लाम्बरावृता सीता शुक्लाम्बरावृता सागरेण परिक्षिप्तम् सागरेण परिक्षिप्तम् श्वेतं पर्वतमास्थिता श्वेतं पर्वतमाश्रिता सागरेण परिक्षिप्तम् सागरेण परिक्षिप्तम् श्वेतं पर्वतमास्थिता श्वेतं पर्वतमास्थिता स्वप्ने चाद्य मया दृष्टा सीता शुक्लाम्बरावृता सागरेण परिक्षिप्तम् श्वेतं पर्वतमास्थिता रामेण संगता सीता रामेण संगता सीता भास्करेण प्रभायथा भास्करेण प्रभायता रामेण संगता सीता रामेण संगता सीता भास्करेण प्रभायथा भास्करेण प्रभायता राघवश्च मया दृष्टः राघवश्च मया दृष्टः चतुर्दन्तं महागजम् चतुर्दन्तं महागजम् राघवश्च मया दृष्टः राघवश्च मया दृष्टः चतुर्दन्तं महागजम् चतुर्दन्तं महागजम् रामेण संगता सीता भास्करेण प्रभायता राघवश्च मया दृष्टः चतुर्दन्तं महागजम् आरूढशैलसङ्काशम् आरूढशैलसङ्काशम् चकास सह लक्ष्मणः चकास सह लक्ष्मणः आरूढशैलसङ्काशम् आरूढशैलसङ्काशम् चकास सह लक्ष्मणः चकास सह लक्ष्मणः ततस्तौ नरशार्दूलौ ततस्तौ नरशार्दूलौ दीप्यमानौ स्वतेजसा दीप्यमानौ स्वतेजसा ततस्तौ नरशार्दूलौ ततस्तौ नरशार्दूलौ दीप्यमानौ स्वतेजसा दीप्यमानौ स्वतेजसा आरूढशैलसङ्काशम् चकास सह लक्ष्मणः ततस्तौ नरशार्दूलौ दीप्यमानौ स्वतेजसा शुक्लमाल्याम्बरधरौ शुक्लमाल्याम्बरधरौ जानकीं पर्युपस्थितौ जानकीं पर्युपस्थितौ शुक्लमाल्याम्बरधरौ शुक्लमाल्याम्बरधरौ जानकीं पर्युपस्थितौ जानकीं पर्युपस्थितौ ततस्तस्य नगस्याग्रे ततस्तस्य नगस्याग्रे ह्याकाशस्तस्य दन्तिनः ह्याकाशस्तस्य दन्तिनः ततस्तस्य नगस्याग्रे ततस्तस्य नगस्याग्रे ह्याकाशस्तस्य दन्तिनः ह्याकाशस्तस्य दन्तिनः शुक्लमाल्याम्बरधरौ जानकीं पर्युपस्थितौ ततस्तस्य नगस्याग्रे ह्याकाशस्तस्य दन्तिनः भर्त्रा परिगृहीतस्य भर्त्रा परिगृहीतस्य जानकी स्कन्धमाश्रिता जानकी स्कन्दमाश्रिता भर्त्रा परिगृहीतस्य भर्त्रा परिगृहीतस्य जानकी स्कन्धमाश्रिता जानकी स्कन्दमाश्रिता भर्तुरङ्कात् समुत्पत्य भर्तुरङ्कात् समुत्पत्य ततः कमललोचना ततः कमललोचना भर्तुरङ्कात् समुत्पत्य भर्तुरङ्कात् समुत्पत्य ततः कमललोचना ततः कमललोचना भर्त
तत्र परिगृहीतस्य जानकी स्कन्दमाश्रिता भर्तुरङ्गात् समुत्पत्य ततः कमललोचना चन्द्रसूर्यौ मया दृष्टौ चन्द्रसूर्यौ मया दृष्टौ पाणिना परिमार्जति पाणिना परिमार्जति चन्द्रसूर्यौ मया दृष्टौ चन्द्रसूर्यौ मया दृष्टौ पाणिना परिमार्जति पाणिना परिमार्जति ततस्ताभ्यां कुमाराभ्यां ततस्ताभ्यां कुमाराभ्याम् आस्थितः स गजोत्तमः आसितः स गजोत्तमः ततस्ताभ्यां कुमाराभ्यां ततस्ताभ्यां कुमाराभ्याम् आस्थितः स गजोत्तमः आस्थितः स गजोत्तमः चन्द्रसूर्यौ मया दृष्टौ पाणिना परिमार्जति ततस्ताभ्यां कुमाराभ्याम् आस्थितः स गजोत्तमः सीतया च विशालाक्ष्या सीतया च विशालाक्ष्या लङ्काया उपरि स्थितः लङ्काया उपरि स्थितः सीतया च विशालाक्ष्या सीतया च विशालाक्ष्या लङ्काया उपरि स्थितः लङ्काया उपरि स्थितः पाण्डरर्षभयुक्तेन पाण्डरर्षभयुक्तेन रथेनाष्टयुजा स्वयं रथेनाष्टयुजा स्वयं पाण्डरर्षभयुक्तेन पाण्डरर्षभयुक्तेन रथेनाष्टयुजा स्वयं रथेनाष्टयुजा स्वयं सीतया च विशालाक्ष्या लङ्काया उपरि स्थितः पाण्डरर्षभयुक्तेन रथेनाष्टयुजा स्वयम् इहोपयातः काकुत्स्थः इहोपयातः काकुत्स्थः सीतया सह भार्यया सीतया सह भार्यया इहोपयातः काकुत्स्थः इहोपयातः काकुत्स्थः सीतया सह भार्यया सीतया सह भार्यया लक्ष्मणेन सह भ्रात्रा लक्ष्मणेन सह भ्रात्रा विमाने पुष्पके स्थितः विमाने पुष्पके स्थितः लक्ष्मणेन सह भ्रात्रा लक्ष्मणेन सह भ्रात्रा विमाने पुष्पके स्थितः विमाने पुष्पके स्थितः इहोपयातः काकुत्स्थः सीतया सह भार्यया लक्ष्मणेन सह भ्रात्रा विमाने पुष्पके स्थितः शुक्लमाल्याम्बरधरो शुक्लमाल्याम्बरधरो लक्ष्मणेन समागतः लक्ष्मणेन समागतः शुक्लमाल्याम्बरधरो शुक्लमाल्याम्बरधरो लक्ष्मणेन समागतः लक्ष्मणेन समागतः आरुह्य पुष्पकं दिव्यम् आरुह्य पुष्पकं दिव्यम् विमानं सूर्यसन्निभम् विमानं सूर्यसन्निभम् आरुह्य पुष्पकं दिव्यम् आरुह्य पुष्पकं दिव्यम् विमानं सूर्यसन्निभम् विमानं सूर्यसन्निभम् शुक्लमाल्याम्बरधरो लक्ष्मणेन समागतः आरुह्य पुष्पकं दिव्यम् विमानं सूर्यसन्निभम् उत्तरां दिशमालोक्य उत्तरां दिशमालोक्य जगाम पुरुषोत्तमः जगाम पुरुषोत्तमः उत्तरां दिशमालोक्य उत्तरां दिशमालोक्य जगाम पुरुषोत्तमः जगाम पुरुषोत्तमः साण्डं त्रिभुवनं भीमं साण्डं त्रिभुवनं भीमं सर्वतः सचराचरम् सर्वतः सचराचरम् साण्डं त्रिभुवनं भीमं साण्डं त्रिभुवनं भीमं सर्वतः सचराचरम् सर्वतः सचराचरम् उत्तरां दिशमालोक्य जगाम पुरुषोत्तमः साण्डं त्रिभुवनं भीमं सर्वतः सचराचरम् एवं स्वप्ने मया दृष्टो एवं स्वप्ने मया दृष्टो रामो विष्णुपराक्रमः रामो विष्णुपराक्रमः
एवं स्वप्ने मया दृष्टो एवं स्वप्ने मया दृष्टो रामो विष्णुपराक्रमः रामो विष्णुपराक्रमः लक्ष्मणेन सह भ्रात्रा लक्ष्मणेन सह भ्रात्रा सीतया सह राघवः सीतया सह राघवः लक्ष्मणेन सह भ्रात्रा लक्ष्मणेन सह भ्रात्रा सीतया सह राघवः सीतया सह राघवः एवं स्वप्ने मया दृष्टो रामो विष्णुपराक्रमः लक्ष्मणेन सह भ्रात्रा सीतया सह राघवः न हि रामो महातेजाः न हि रामो महातेजाः शक्यो जेतुं सुरासुरैः शक्यो जेतुं सुरासुरैः न हि रामो महातेजाः न हि रामो महातेजाः शक्यो जेतुं सुरासुरैः शक्यो जेतुं सुरासुरैः राक्षसैर्वापि चान्यैर्वा राक्षसैर्वापि चान्यैर्वा स्वर्गपापजनैरिव स्वर्गपापजनैरिव राक्षसैर्वापि चान्यैर्वा राक्षसैर्वापि चान्यैर्वा स्वर्गपापजनैरिव स्वर्गपापजनैरिव न हि रामो महातेजाः शक्यो जेतुं सुरासुरैः राक्षसैर्वापि चान्यैर्वा स्वर्गपापजनैरिव रावणश्च मया दृष्टः रावणश्च मया दृष्टः शितौ तैलसमुक्षितः शितौ तैलसमुक्षितः रावणश्च मया दृष्टः रावणश्च मया दृष्टः शितौ तैलसमुक्षितः शितौ तैलसमुक्षितः रक्तवासापि बन्मत्तः रक्तवासापि बन्मत्तः करवीरकृतस्रजः करवीरकृतस्रजः रक्तवासापि बन्मत्तः रक्तवासापि बन्मत्तः करवीरकृतस्रजः करवीरकृतस्रजः रावणश्च मया दृष्टः शितौ तैलसमुक्षितः रक्तवासापि बन्मत्तः करवीरकृतस्रजः विमानात् पुष्पकादद्य विमानात् पुष्पकादद्य रावणः पतितो भुवि रावणं पतितो भुवि विमानात् पुष्पकादद्य विमानात् पुष्पकादद्य रावणः पतितो भुवि रावणं पतितो भुवि दृश्यमाणस्त्रिया दृष्टो दृश्यमानस्त्रिया दृष्टो मुण्ढः कृष्णाम्बरः पुनः मुण्डः कृष्णाम्बरः पुनः दृश्यमाणस्त्रिया दृष्टो दृश्यमानस्त्रिया दृष्टो मुण्ढः कृष्णाम्बरः पुनः मुण्डः कृष्णाम्बरः पुनः विमानादोषकादद्य रावणं पतितो भुवि कृष्यमानस्त्रिया दृष्टो मुण्डः कृष्णाम्बरः पुनः रथेन खरयुक्तेन रथेन करयुक्तेन रक्तमाल्यानुलेपनः रक्तमाल्यानुलेपनः रथेन खरयुक्तेन रथेन करयुक्तेन रक्तमाल्यानुलेपनः रक्तमाल्यानुलेपनः पिबंस्तैलं हसन्नृत्यन् विवंसैलं हसन्नृत्यन् भ्रान्तचित्ताकुलेन्द्रियः भ्रान्तचित्ताकुलेन्द्रियः पिबंस्तैलं हसन्नृत्यन् विवंसैलं हसन्नृत्यन् भ्रान्तचित्ताकुलेन्द्रियः भ्रान्तचित्ताकुलेन्द्रियः रथेन करयुक्तेन रक्तमाल्यानुलेपनः विवंसैलं हसन्नृत्यन् भ्रान्तचित्ताकुलेन्द्रियः गर्दभेन ययौ शीघ्रम् गर्दभेन ययौ शीघ्रम् दक्षिणां दिशमास्थितः दक्षिणां दिशमास्थितः गर्दभेन ययौ शीघ्रम् गर्दभेन ययौ शीघ्रम् दक्षिणां दिशमास्थितः दक्षिणां दिशमास्थितः पुनरेव मया दृष्टो पुनरेव मया दृष्टो रावणो राक्षसेश्वरः
रावणो राक्षसेश्वरः पुनरेव मया दृष्टो रावणो राक्षसेश्वरः गर्दभेन ययौ शीघ्रम् दक्षिणां दिशमास्थितः पुनरेव मया दृष्टो रावणो राक्षसेश्वरः पतितो वाक्षिरा भूमौ गर्दभात् भयमोहितः पतितो वाक्षिरा भूमौ गर्दभात् भयमोहितः सहसोत्थाय सम्भ्रान्तो भयार्तो मदविह्वलः सहसोत्थाय सम्भ्रान्तो भयार्तो मदविह्वलः पतितो वाक्षिरा भूमौ गर्दभात् भयमोहितः सहसोत्थाय सम्भ्रान्तो भयार्तो मदविह्वलः उन्मत्त इव दिग्वास दुर्वाक्यं प्रलपन्मुहुः उन्मत्त इव दिग्वास दुर्वाक्यं प्रलपन्मुहुः दुर्गन्धं दुस्सहं घोरं तिमिरं नरकोपमम् दुर्गन्धं दुस्सहं घोरं तिमिरं नरकोपमम् उन्मत्त इव दिग्वास दुर्वाक्यं प्रलपन्मुहुः दुर्गन्धं दुस्सहं घोरं तिमिरं नरकोपमम् मलपङ्कं प्रविश्याशु मग्नस्तत्र स रावणः मलपङ्कं प्रविश्याशु मग्नस्तत्र स रावणः कण्ठे बद्ध्वा दशग्रीवं प्रमदा रक्तवासिनी कण्ठे बद्ध्वा दशग्रीवं प्रमदा रक्तवासिनी मलपङ्कं प्रविश्याशु मग्नस्तत्र स रावणः कण्ठे बद्ध्वा दशग्रीवं प्रमदा रक्तवासिनी कालीकर्दमलिप्ताङ्गी दिशं यां यां प्रकर्षति कालीकर्दमलिप्ताङ्गी दिशं यां यां प्रकर्षति एवं तत्र मया दृष्टः कुम्भकर्णो निशाचरः एवं तत्र मया दृष्टः कुम्भकर्णो निशाचरः कालीकर्दमलिप्ताङ्गी दिशं यां यां प्रकर्षति एवं तत्र मया दृष्टः कुम्भकर्णो निशाचरः रावणस्य सुता सर्वे मुण्डास्तैलसमुक्षिताः रावणस्य सुता सर्वे मुण्डास्तैलसमुक्षिताः वराहेण दशग्रीवः शिंशुमारेण चेन्द्रजित् वराहेण दशग्रीवः शिंशुमारेण चेन्द्रजित् रावणस्य सुता सर्वे मुण्डास्तैलसमुक्षिताः वराहेण दशग्रीवः
सिंशुमारेण चेन्द्रजित् उष्ट्रेण कुम्भकर्णश्च उष्ट्रेण कुम्भकर्णश्च प्रयातो दक्षिणां दिशम् प्रयातो दक्षिणां दिशम् उष्ट्रेण कुम्भकर्णश्च उष्ट्रेण कुम्भकर्णश्च प्रयातो दक्षिणां दिशम् प्रयातो दक्षिणां दिशम् एकस्तत्र मया दृष्टः एकस्तत्र मया दृष्टः श्वेतच्छत्रो विभीषणः श्वेतच्छत्रो विभीषणः एकस्तत्र मया दृष्टः एकस्तत्र मया दृष्टः श्वेतच्छत्रो विभीषणः श्वेतच्छत्रो विभीषणः उष्ट्रेण कुम्भकर्णश्च प्रयातो दक्षिणां दिशम् एकस्तत्र मया दृष्टः श्वेतच्छत्रो विभीषणः शुक्लमाल्याम्बरधरः शुक्लमाल्याम्बरधरः शुक्लगन्धानुलेपनः शुक्लगन्धानुलेपनः शुक्लमाल्याम्बरधरः शुक्लमाल्याम्बरधरः शुक्लगन्धानुलेपनः शुक्लगन्धानुलेपनः शङ्खदुन्दुभिर्घोषैः शङ्खदुन्दुभिर्घोषैः नृत्यगीतैरलङ्कृतः नृत्यगीतैरलङ्कृतः शङ्खदुन्दुभिर्घोषैः शङ्खदुन्दुभिर्घोषैः नृत्यगीतैरलङ्कृतः नृत्यगीतैरलङ्कृतः शुक्लमाल्याम्बरधरः शुक्लगन्धानुलेपनः शङ्खदुन्दुभिर्घोषैः नृत्यगीतैरलङ्कृतः आरुह्य शैलसङ्काशम् आरुह्य शैलसङ्काशम् मेघस्तनितनिस्वनम् मेघस्तनितनिस्वनम् आरुह्य शैलसङ्काशम् आरुह्य शैलसङ्काशम् मेघस्तनितनिस्वनम् मेघस्तनितनिस्वनम् चतुर्दन्तं गजं दिव्यम् चतुर्दन्तं गजं दिव्यम् आस्ते तत्र विभीषणः आस्ते तत्र विभीषणः चतुर्दन्तं गजं दिव्यम् चतुर्दन्तं गजं दिव्यम् आस्ते तत्र विभीषणः आस्ते तत्र विभीषणः आरुह्य शैलसङ्काशम् मेघस्तनितनिस्वनम् चतुर्दन्तं गजं दिव्यम् आस्ते तत्र विभीषणः चतुर्भिः सचिवैः सार्धम् चतुर्भिः सचिवैः सार्धम् वैहायसमुपस्थितः वैहायसमुपस्थितः चतुर्भिः सचिवैः सार्धम् चतुर्भिः सचिवैः सार्धम् वैहायसमुपस्थितः वैहायसमुपस्थितः समाजश्च मया दृष्टो समाजश्च मया दृष्टो गीतवादित्रनिस्वनः गीतवादित्रनिस्वनः समाजश्च मया दृष्टो समाजश्च मया दृष्टो गीतवादित्रनिस्वनः गीतवादित्रनिस्वनः चतुर्भिः सचिवैः सार्धम् वैहायसमुपस्थितः समाजश्च मया दृष्टो गीतवादित्रनिस्वनः पिबतां रक्तमाल्यानां पिबतां रक्तमाल्यानां रक्षसां रक्तवाससां रक्षसां रक्तवाससां पिबतां रक्तमाल्यानां पिबतां रक्तमाल्यानां रक्षसां रक्तवाससां रक्षसां रक्तवाससां लङ्का चेयं पुरी रम्या लङ्का चेयं पुरी रम्या सवाजिरथकुञ्जरा सवाजिरथकुञ्जरा लङ्का चेयं पुरी रम्या लङ्का चेयं पुरी रम्या सवाजिरथकुञ्जरा सवाजिरथकुञ्जरा पिबतां रक्तमाल्यानां रक्षसां रक्तवाससां लङ्का चेयं पुरी रम्या सवाजिरथकुञ्जरा सागरे पतिता दृष्टा सागरे पतिता दृष्टा भग्नगोपुरतोरणा भग्नगोपुरतोरणा सागरे पतिता दृष्टा सागरे पतिता दृष्टा भग्नगोपुरतोरणा भग्नगोपुरतोरणा
लङ्का दृष्टा मया स्वप्ने लङ्का दृष्टा मया स्वप्ने रावणेनाभिरक्षिता रावणेनाभिरक्षिता लङ्का दृष्टा मया स्वप्ने लङ्का दृष्टा मया स्वप्ने रावणेनाभिरक्षिता रावणेनाभिरक्षिता सागरे पतिता दृष्टा भग्नगोपुरतोरणा लङ्का दृष्टा मया स्वप्ने रावणेनाभिरक्षिता दग्धा रामस्य दूतेन दग्धा रामस्य दूतेन वानरेण तरस्विना वानरेण तरस्विना दग्धा रामस्य दूतेन दग्धा रामस्य दूतेन वानरेण तरस्विना वानरेण तरस्विना पीत्वा तैलं प्रनृत्ताश्च पीत्वा तैलं प्रनृत्ताश्च प्रहसन्त्यो महास्वनाः प्रहसन्त्यो महास्वनाः पीत्वा तैलं प्रनृत्ताश्च पीत्वा तैलं प्रनृत्ताश्च प्रहसन्त्यो महास्वनाः प्रहसन्त्यो महास्वनाः दग्धा रामस्य दूतेन वानरेण तरस्विना पीत्वा तैलं प्रनृत्ताश्च प्रहसन्त्यो महास्वनाः लङ्कायां भस्मरूक्षायां लङ्कायां भस्मरूक्षायां प्रविष्टा राक्षसस्त्रियः प्रविष्टा राक्षसस्त्रियः लङ्कायां भस्मरूक्षायां लङ्कायां भस्मरूक्षायां प्रविष्टा राक्षसस्त्रियः प्रविष्टा राक्षसस्त्रियः कुम्भकर्णादयश्चेमे कुम्भकर्णादयश्चेमे सर्वे राक्षसपुङ्गवाः सर्वे राक्षसपुङ्गवाः कुम्भकर्णादयश्चेमे कुम्भकर्णादयश्चेमे सर्वे राक्षसपुङ्गवाः सर्वे राक्षसपुङ्गवाः लङ्कायां भस्मरूक्षायां प्रविष्टा राक्षसस्त्रियः कुम्भकर्णादयश्चेमे सर्वे राक्षसपुङ्गवाः रक्तं निवसनं गृह्य रक्तं निवसनं गृह्य प्रविष्टा गोमयह्रदे प्रविष्टा गोमयह्रदे रक्तं निवसनं गृह्य रक्तं निवसनं गृह्य प्रविष्टा गोमयह्रदे प्रविष्टा गोमयह्रदे अपगच्छत नश्यध्वम् अपगच्छत नश्यध्वम् सीतामापस राघवः सीतामापस राघवः अपगच्छत नश्यध्वम् अपगच्छत नश्यध्वम् सीतामापस राघवः सीतामापस राघवः रक्तं निवसनं गृह्य प्रविष्टा गोमयह्रदे अपगच्छत नश्यध्वम् सीतामापस राघवः घातयेत् परमामर्षि घातयेत् परमामर्षि सर्वैः सार्धं हि राक्षसैः सर्वैः सार्धं हि राक्षसैः घातयेत् परमामर्षि घातयेत् परमामर्षि सर्वैः सार्धं हि राक्षसैः सर्वैः सार्धं हि राक्षसैः प्रियां बहुमतां भार्यां प्रियां बहुमतां भार्यां वनवासमनुव्रतां वनवासमनुव्रतां प्रियां बहुमतां भार्यां प्रियां बहुमतां भार्यां वनवासमनुव्रतां वनवासमनुव्रतां घातयेत् परमामर्षि सर्वैः सार्धं हि राक्षसैः प्रियां बहुमतां भार्यां वनवासमनुव्रतां भत्सितां तर्जितां वापि भर्त्सितां तर्जितां वापि नानुमंस्यति राघवः नानुमंस्यति राघवः भत्सितां तर्जितां वापि भर्त्सितां तर्जितां वापि नानुमंस्यति राघवः नानुमंस्यति राघवः
तदलं क्रूरवाक्यैर्वः तदलं क्रूरवाक्यैर्वः सान्त्वमेवाभिधीयताम् सान्त्वमेवाभिधीयताम् तदलं क्रूरवाक्यैर्वः तदलं क्रूरवाक्यैर्वः सान्त्वमेवाभिधीयताम् सान्त्वमेवाभिधीयताम् भर्त्सितां तर्जितां वापि नानुमंस्यति राघवः तदलं क्रूरवाक्यैर्वः सान्त्वमेवाभिधीयताम् अभियाचामवैदेहीम् अभियाचामवैदेही एतद्धि मम रोचते एतद्धि मम रोचते अभियाचामवैदेहीम् अभियाचामवैदेही एतद्धि मम रोचते एतद्धि मम रोचते यस्यामेवं विधः स्वप्नो यस्यामेवं विधः स्वप्नो दुःखितायां प्रदृश्यते दुःखितायां प्रदृश्यते यस्यामेवं विधः स्वप्नो यस्यामेवं विधः स्वप्नो दुःखितायां प्रदृश्यते दुःखितायां प्रदृश्यते अभियाचामवैदेही एतद्धि मम रोचते यस्यामेवं विधः स्वप्नो दुःखितायां प्रदृश्यते सा दुःखैर्विविधैर्मुक्ता सा दुःखैर्विविधैर्मुक्ता प्रियं प्राप्नोत्यनुत्तमम् प्रियं प्राप्नोत्यनुत्तमम् सा दुःखैर्विविधैर्मुक्ता सा दुःखैर्विविधैर्मुक्ता प्रियं प्राप्नोत्यनुत्तमम् प्रियं प्राप्नोत्यनुत्तमम् भर्त्सितामपि याचध्वम् भर्त्सितामपि याचध्वम् राक्षस्य किं विवक्षया राक्षस्य किं विवक्षया भर्त्सितामपि याचध्वम् भर्त्सितामपि याचध्वम् राक्षस्य किं विवक्षया राक्षस्य किं विवक्षया सा दुःखैर्विविधैर्मुक्ता प्रियं प्राप्नोत्यनुत्तमम् भर्त्सितामपि याचध्वम् राक्षस्य किं विवक्षया राघवाधिभयं घोरम् राघवाधिभयं घोरम् राक्षसानाम् उपस्थितम् राक्षसानाम् उपस्थितम् राघवाधिभयं घोरम् राघवाधिभयं घोरम् राक्षसानाम् उपस्थितम् राक्षसानाम् उपस्थितम् प्रणिपात प्रसन्ना हि प्रणिपात प्रसन्ना हि मैथिली जनकात्मजा मैथिली जनकात्मजा प्रणिपात प्रसन्ना हि प्रणिपात प्रसन्ना हि मैथिली जनकात्मजा मैथिली जनकात्मजा राघवाधिभयं घोरम् राक्षसानाम् उपस्थितम् प्रणिपात प्रसन्ना हि मैथिली जनकात्मजा अलमेषा परित्रातुम् अलमेषा परित्रातुम् राक्षसीर्महतो भयात् राक्षसीर्महतो भयात् अलमेषा परित्रातुम् अलमेषा परित्रातुम् राक्षसीर्महतो भयात् राक्षसीर्महतो भयात् अपि चास्या विशालाक्ष्या अपि चास्या विशालाक्ष्या न किञ्चिदुपलक्ष्ये न किञ्चिदुपलक्ष्ये अपि चास्या विशालाक्ष्या अपि चास्या विशालाक्ष्या न किञ्चिदुपलक्ष्ये न किञ्चिदुपलक्ष्ये अलमेषा परित्रातुम् राक्षसीर्महतो भयात् अपि चास्या विशालाक्ष्या न किञ्चिदुपलक्ष्ये विरूपमपि चाङ्गेषु विरूपमपि चाङ्गेषु सुसूक्ष्ममपि लक्षणम् सुसूक्ष्ममपि लक्षणम् विरूपमपि चाङ्गेषु विरूपमपि चाङ्गेषु सुसूक्ष्ममपि लक्षणम् सुसूक्ष्ममपि लक्षणम् छाया वैगुण्यमात्रं तु छाया वैगुण्यमात्रं तु शङ्के दुःखमुपस्थितम् शङ्के दुःखमुपस्थितम् छाया वैगुण्यमात्रं तु छाया वैगुण्यमात्रं तु शङ्के दुःखमुपस्थितम् शङ्के दुःखमुपस्थितम्
विरूपमपि चाङ्गेषु सुसूक्ष्ममपि लक्षणम् छाया वैगुण्यमात्रं तु शङ्के दुःखमुपस्थितम् अदुःखार्हामिमां देवीम् अदुःखार्हामिमां देवीम् वैहायसमुपस्थिताम् वैहायसमुपस्थिताम् अदुःखार्हामिमां देवीम् अदुःखार्हामिमां देवीम् वैहायसमुपस्थिताम् वैहायसमुपस्थिताम् अर्थसिद्धिं तु वैदेह्याः अर्थसिद्धिं तु वैदेह्याः पश्याम्यहमुपस्थिताम् पश्याम्यहमुपस्थिताम् अर्थसिद्धिं तु वैदेह्याः अर्थसिद्धिं तु वैदेह्याः पश्याम्यहमुपस्थिताम् पश्याम्यहमुपस्थिताम् अदुःखार्हामिमां देवी वैहायसमुपस्थिताम् अर्थसिद्धिं तु वैदेह्याः पश्याम्यहमुपस्थिताम् राक्षसेन्द्रविनाशं च राक्षसेन्द्रविनाशं च विजयं राघवस्य च विजयं राघवस्य च राक्षसेन्द्रविनाशं च राक्षसेन्द्रविनाशं च विजयं राघवस्य च विजयं राघवस्य च निमित्तभूतमेतत्तु निमित्तभूतमेतत्तु श्रोतुमस्य महत्प्रियम् श्रोतुमस्य महत्प्रियम् निमित्तभूतमेतत्तु निमित्तभूतमेतत्तु श्रोतुमस्य महत्प्रियम् श्रोतुमस्य महत्प्रियम् राक्षसेन्द्रविनाशं च विजयं राघवस्य च निमित्तभूतमेतत्तु श्रोतुमस्य महत्प्रियम् दृश्यते च स्फुरच्चक्षुः दृश्यते च स्फुरच्चक्षुः पद्मपत्रमिवायतम् पद्मपत्रमिवायतम् दृश्यते च स्फुरच्चक्षुः दृश्यते च स्फुरच्चक्षुः पद्मपत्रमिवायतम् पद्मपत्रमिवायतम् ईषच्च हृषितो वास्य ईशश्च कृषितो वास्य दक्षिणाया ह्यदक्षिणः दक्षिणाया ह्यदक्षिणः ईषच्च हृषितो वास्य ईशश्च कृषितो वास्य दक्षिणाया ह्यदक्षिणः दक्षिणाया ह्यदक्षिणः दृश्यते च स्फुरच्चक्षुः पद्मपत्रमिवायतम् ईशश्च कृषितो वास्य दक्षिणाया ह्यदक्षिणः अकस्मादेव वैदेह्या अकस्मादेव वैदेह्या बाहुरेकप्रकम्पते बाहुरेकप्रकम्पते अकस्मादेव वैदेह्या अकस्मादेव वैदेह्या बाहुरेकः प्रकम्पते बाहुरेकप्रकम्पते करेणुहस्तप्रतिमः करेणुहस्तप्रतिमः सव्यश्चोरुरनुत्तमः सव्यश्चोरुरनुत्तमः करेणुहस्तप्रतिमः करेणुहस्तप्रतिमः सव्यश्चोरुरनुत्तमः सव्यश्चोरुरनुत्तमः वेपमानः सूचयति लेपमानः सूचयति राघवं पुरतस्थितम् राघवं पुरतस्थितम् वेपमानः सूचयति वेपमानः सूचयति राघवं पुरतस्थितम् राघवं पुरतस्थितम् अकस्मादेव वैदेह्या बाहुरेकप्रकम्पते करेणुहस्तप्रतिमः सव्यश्चोरुरनुत्तमः वेपमानः सूचयति राघवं पुरतस्थितम् पक्षी च शाखानिलयः प्रहृष्टः पक्षी च शाखानिलयः प्रहृष्टः पुनः पुनश्चोत्तमसान्त्ववादी पुनः पुनश्चोत्तमसान्त्ववादी पक्षी च शाखानिलयः प्रहृष्टः पक्षी च शाखानिलयः प्रहृष्टः पुनः पुनश्चोत्तमसान्त्ववादी पुनः पुनश्चोत्तमसान्त्ववादी
सुस्वागतां वाचमुदीरयाणः सुस्वागतां वाचमुदीरयाणः पुनः पुनश्चोदयतीव हृष्टः पुनः पुनश्चोदयतीव हृष्टः सुस्वागतां वाचमुदीरयाणः सुस्वागतां वाचमुदीरयाणः पुनः पुनश्चोदयतीव हृष्टः पुनः पुनश्चोदयतीव हृष्टः पक्षी च शाकानिलयः प्रहृष्टः पुनः पुनश्चोत्तमसान्त्ववादी सुस्वागतां वाचमुदीरयाणः पुनः पुनश्चोदयतीव हृष्टः ततः सा ह्रीमती बाला ततः सा ह्रीमती बाला भर्तुर्विजयहर्षिता भर्तुर्विजयहर्षिता ततः सा ह्रीमती बाला ततः सा ह्रीमती बाला भर्तुर्विजयहर्षिता भर्तुर्विजयहर्षिता अवोचद्यदि तत्तथ्यम् अवोचद्यदि तत्तद्यम् भवेयं शरणं हि वः भवेयं शरणं हि वः अवोचद्यदि तत्तथ्यम् अवोचद्यदि तत्तद्यम् भवेयं शरणं हि वः भवेयं शरणं हि वः ततः सा ह्रीमती बाला भर्तुर्विजयहर्षिता अवोचद्यदि तत्तद्यम् भवेयं शरणं हि वः इत्यार्षे श्रीमद् रामायणे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे त्रिजटा स्वप्नो नाम सप्तविंशः सर्गः जानकीकान्तस्मरणं जय जय राम राम।